प्रपञ्चपर्यटने। प्रपञ्चपर्यटने। कराङ्गुलिनखोत्पन्न नारायण दशाकृतिः महापाशुपतास्त्राग्निर्दग्धासुरसैनिका कामेश्वरास्त्र निर्दग्ध सबण्डासुरशून्यता ब्रह्मोपेन्द्र महेन्द्रादिदेव संस्तुत वैभव हरनेत्राग्निसन्दग्ध काम सञ्जीवनौषधिः श्रीमद्वाघवकूटैकस्वरूपमुखपङ्कज कण्ठादक्कडिपर्यन्तमध्यकूटस्वरूपिणी शक्तिकूटैकतापन्नकट्यदोभागदारिणी मूला समयान्तस्था समयाचारतत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मणिपूरान्धरुता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्धरालस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी तटीलता समरुचिः षट्चक्रोपरि संस्थिता महाशक्तिः कुण्डलिनी विसतन्तुतरीयसी भवानी भावनागम्या भवारण्यकुटारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवध्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा नीरागारागमथनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा मोहनाशिनी निर्ममा ममताहन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निःसंशया संशयज्ञी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा निस्तुला नीलशिखुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा दुष्टदूरा दुराचारशमनी दोषवर्जिता सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मयी माहेश्वरी महादेवी महालक्ष्मी प्रिया महारूपा महापूज्या महापातकनाशिनी अप्रमेया स्वप्रकाशा मनोवाचा मगोचरा चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री जागृति सन्ध्या निजपतिनैषेविका तत्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निःसीमहिमा नित्ययौवनामदशालिनी मदभूषितरत्नाक्षी मदपाटलखण्डभूः चन्द्रनन्द्रवदिताङ्गी चापेयकुसुमप्रिया कुशला कोमलाकारा कुरुकुलाकुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिर्पुष्टिर्मतिर्धृतिः शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी बिन्दुतर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीमशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा अनघात्कुतचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासातिशयज्ञाता षडध्वातीतरूपिणी अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका। आबालगोपगीता सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकं। ಈಗ ಪೂರ್ಣಾಹುತಿ ಆಗುತ್ತೆ. ಕೂತಿರೋರು ಯಾರು ಎದ್ದೇಳಬಾರ್ದು. ಪೂರ್ಣಾಹುತಿ ಆದ ನಂತರ ಮತ್ತೊಮ್ಮೆ ಲಲಿತಾ ಸಹಸ್ರನಾಮ ಇರುತ್ತೆ. ದಯಮಾಡಿ ಕೂತಿರೋರು ಅಲ್ಲೇ ಕೂತ್ಕೊಳ್ಬೇಕಂತ ಪ್ರಾರ್ಥನೆ. ಯಾರು ಎದ್ದೇಳಬಾರ್ದು, ಗುಂಪು ಘೋಷಣೆ ಮಾಡಬಾರ್ದು. ದಯವಿಟ್ಟು ಅಲ್ಲೇ ಕೂತ್ಕೊಳ್ಳಿ. ಪೂರ್ಣಾಹುತಿ ನಂತರ ಮತ್ತೆ ಲಲಿತಾ ಸಹಸ್ರನಾಮ ಪ್ರಾರಂಭ ಆಗುತ್ತೆ. ಆಮೇಲೆ ಮಹಾಮಂಗಳಾರತಿ, ಶ್ರೀ ಪ್ರಸಾದ ವಿನಿಯೋಗ. महालक्ष्मी नमोऽस्तु ते, महालक्ष्मी नमोऽस्तु ते। महालक्ष्मी नमोऽस्तु ते, पद्मासनवासिनि देवी, भक्तर पालक देवी। महालक्ष्मी नमोऽस्तु ते, पद्मासनवासिनि देवी, पद्मासनवासिनि देवी। ॐ श्री विष्णुवे नमः स्वाहा। विष्णुवे इदं नमः। ಎಲ್ಲರೂ ಹೇಳ್ಕೋಬಹುದು. ನಾನು ಇವಾಗ ಶ್ಲೋಕದಲ್ಲಿ ಸ್ವಾಹ ದಯಮಾಡಿ ಎಲ್ಲರೂ ಹೇಳ್ಕೋಬಹುದು. ಓಂ ಲಕ್ಷ್ಮೇ ದೇವತಾದೇವಂ ನಮೋ ನಮಃ ಶಿವಾಯ. ಓಂ ಶ್ರೀ ವಿಷ್ಣುವೇ ನಮಃ ಸ್ವಾಹ. ವಿಷ್ಣುವೇ ಇದಂ ನಮಃ. ಓಂ ಶ್ರೀ ವಿಷ್ಣುವೇ ನಮಃ ಸ್ವಾಹ. ವಿಷ್ಣುವೇ ಇದಂ ನಮಃ. ಓಂ ಶ್ರೀ ಮಹಾವಿಷ್ಣುವೇ ನಮಃ ಸ್ವಾಹ. ಮಹಾವಿಷ್ಣುವೇ ಇದಂ ನಮಃ. ಓಂ ಶ್ರೀ ಹರಯೇ ನಮಃ ಸ್ವಾಹ. ಇದಂ ನಮಃ. ಅಲ್ಲಲ್ಲ, ಅಲ್ಲಿ ಕೇಳಿ ನೋಡಿ ಅಲ್ಲಿ. ಓಂ ಶ್ರೀ ಕೃಷ್ಣಾಯ ನಮಃ ಸ್ವಾಹ. ಓಂ ಶ್ರೀ ಅಧೋಕ್ಷಜಾಯ ನಮಃ ಸ್ವಾಹ. ಓಂ ಶ್ರೀ ಕೇಶವಾಯ ನಮಃ ಸ್ವಾಹ. ಓಂ ಶ್ರೀ ಮಾಧವಾಯ ನಮಃ ಸ್ವಾಹ. ಓಂ ಶ್ರೀ ರಾಮಾಯ ನಮಃ ಸ್ವಾಹ. ಶ್ರೀರಾಮಾಯ ನಮಃ. ಓಂ ಶ್ರೀ ಅಚ್ಯುತಾಯ ನಮಃ ಸ್ವಾಹ. ಅಚ್ಯುತಾಯ ನಮಃ. ಓಂ ಶ್ರೀ ಪುರುಷೋತ್ತಮಾಯ ನಮಃ ಸ್ವಾಹ. ಪುರುಷೋತ್ತಮಾಯ ನಮಃ. ಓಂ ಶ್ರೀ ಗೋವಿಂದಾಯ ನಮಃ ಸ್ವಾಹ. ಗೋವಿಂದಾಯ ನಮಃ. ಓಂ ಶ್ರೀ ವಾಮನಾಯ ನಮಃ ಸ್ವಾಹ. ಓಂ ಶ್ರೀ ತ್ರಿವಿಕ್ರಮಾಯ ನಮಃ ಸ್ವಾಹ. ಓಂ ಶ್ರೀ ವಾಸುದೇವಾಯ ನಮಃ ಸ್ವಾಹ. ಶ್ರೀ ಜಗದ್ಧಾರಾಯ ನಮಃ ಸ್ವಾಹ. ಓಂ ಶ್ರೀ ಶೇಷಕಲ್ಪನಿವಾಸಿನೇ ಸ್ವಾಹ. ಶೇಷಕಲ್ಪನಿವಾಸಿನೇ ಇದಂ ನಮಃ. ಓಂ ಶ್ರೀ ಸಂಕರ್ಷಣಾಯ ನಮಃ ಸ್ವಾಹ. ಸಂಕರ್ಷಣಾಯ ನಮಃ. ಓಂ ಶ್ರೀ ಋಷಿಕೇಶಾಯ ನಮಃ ಸ್ವಾಹ. ಋಷಿಕೇಶಾಯ ನಮಃ. ಓಂ ಶ್ರೀ ಪದ್ಮನಾಭಾಯ ನಮಃ ಸ್ವಾಹ. ಪದ್ಮನಾಭಾಯ ನಮಃ. ಓಂ ಶ್ರೀ ಮಧುಸೂದನಾಯ ನಮಃ ಸ್ವಾಹ. ಮಧುಸೂದನಾಯ ನಮಃ. ಓಂ ಹಿರಣ್ಯವರ್ಣಾಂ ಹರಿಣೀಂ ಸುವರ್ಣರಜತ ಚಂದ್ರಾಂ ಹಿರಣ್ಮಯೀಂ ಲಕ್ಷ್ಮೀಂ ಜಾತವೇದೋ ಮಹಾವಹ ತಾಂ ಮಾವಹ ಜಾತವೇದೋ ಲಕ್ಷ್ಮೀರ್ಮನಪದಾಮಿನೀ ಯಸ್ಯಾಂ ಹಿರಣ್ಯಂ ಚಿಂತೆಯಂ ಕಾಮಶ್ವಂ ಪುರುಷಾನಹಂ ಅಶ್ವಪೂರ್ವಾಂ ಪ್ರಥಮಸ್ಯಾಂ ಹಸ್ತಿನಾಥ ಪ್ರಮೋದಿನೀಂ ಪ್ರಿಯಂ ದೇವೀಮುಪಹ್ವಯೇ ಶ್ರೀರ್ಮಾ ದೇವೀ ವಿದದಾಂ ತಾಂ ಕೋಷ್ಠಿತಾಂ ಹಿರಣ್ಯಪ್ರಾಕಾರಾಮಾದ್ರಾಂ ಜ್ವಲಂತೀಂ ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ ಪದ್ಮೇ ಸ್ಥಿರಾಂ ಪದ್ಮವರ್ಣಾಂ ತ್ವಾಮಿವೋಪಹ್ವಯೇ ಶ್ರಿಯಂ. चन्द्रां प्रभातां ज्वलन्तीं लोके देवदुष्टां दारां तां पद्मिनीमीकरणमां प्रपद्ये लक्ष्मीर्मे रक्षतां त्वां गणे। आदित्यवर्णे तवसोरिजातो वनस्पतिस्तव वत्सोदभिन्नः तस्य फलानि तवसानुसन्तु मायां तरायाश्च वाक्या लक्ष्मीः उपैतु मां देवदवकीर्तिश्चमणिनाथः प्रातर्भूतोऽस्ति राष्ट्रेऽस्मिन् कीर्तिवृद्धं दधातु मे सुप्तिमादामलाभ्येत्तामलक्ष्मीर्नाशयाम्यहम् अभोगिवनवृत्तिञ्च सर्वान् निर्णमनेग्रहात् मन्त्रद्वारान्तरादयां ईश्वरीं सर्वभूतानां स्वामिमोपस्मये श्रियं वरदत्ता ममाभोजं वाजस्तस्य पशूनां रूपवन्यस्यामै श्रीं श्रीरां विदः वर्धमेन प्रजा भूता नैसम्भववर्धमा श्रियं वासय मे कुले मातरं पद्मालिनीम् आपसृजन्तस्तिग्धानि चित्ते गृहे देवी मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यत्करणीं विष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावह जातवेदो लक्ष्मीर्मनः यस्यां हिरण्यं प्रभो गङ्गावो रास्योद्वान् विन्देयं पुरुषानहम्। तन्नो लक्ष्मीः प्रचोदयात्। तनः परिषदति ज्वलन्तीं वैरोचनीं कर्मफले सुयुक्तां दुर्गां देवीं शरणमहं प्रपद्ये। सुरभिरते नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति हृदि दुर्गाणि स्वाहा। विश्वादिनादर्शः जातवेदस्य पञ्चनालाकविराटवरे अग्ने अग्निवन्नदा गृणास्माकं भोग्यजातनोनां मृतनादिदवन्दः वक्रपत्नीं हयवरमात् सनः परिजनं दुर्गाणि स्वाक्षापदेवोदिविदात्यग्निः रत्नाङ्गमेभ्यात्मयोजनादहोदानभ्यश्च वार्ताग्ने सर्वं विक्रयस्मात् तस्मिन् जलो भवमायस्व गोभिर्दुष्टनिषत्कुन्तवेन्दोविष्टोरनुसञ्चरेम नागस्य पृष्ठमविरुन्दता नो वैष्णवीं लोकायवहरेन्द कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात्। ॐ विदर्भस्वविभत्सवे देवाय हरिपदं सुमोहमस्य भागं दुरे विष्णुर्विष्णुर्विष्णुः। ॐ शञ्च मे वयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सौभरतश्च मे भक्तञ्च मे द्रविडञ्च मे श्रेयश्च मे वश्यश्च मे द्रविडञ्च मे यन्ता च मे दत्ता च मे क्षेमश्च मे विश्वे च मे धामावित्तं च मे नवित्रं च मे श्रद्धा च मे पूषा च मे पशुश्च मे चिरयुश्च मे स्वाहा। ॐ या फलनेभ्य अपला पुष्पायास्त पुष्पिणे बृहस्पते वृतोत्थानामञ्जहन्तगं स्वाहा। पूर्णावतिवसोत्थानमहोत्सवः शुभमहोत्सव अस्ति गण्डन्तो शुभमहोत्सव अस्तु सुप्रतिष्ठितम् अस्तु। ॐ धातवेदसे नमः दिवेदः सनःपरिषदतिरुद्धानि विश्वानामेव सिन्धुं धुरिताग्निः रामज्ञवर्णां तव धातुरन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसितरसे नमः। पूर्णाङ्गसोद्धारमहोत्सवः शुभमहोत्सव अस्ति न गन्धन्तो शुभमहोत्सव अस्तु सुप्रतिष्ठितम् अस्तु। विघ्नेश्वर स्वामी नमः। धूपम् प्रपञ्चपर्यटने, प्रपञ्चपर्यटने।